Hare Krishna, everyone. We are learning Guru Paduka Stotram. We have learned 7 verses so far. Today we will learn from the 8th verse onwards. Repeat after me. Swarcha Swarcha Paranam Paranam Akhileshta Akhileshta Dabhyam Dabhyam Swaha Swaha Sahayaksha Sahayaksha Dhurandharabhyam Dhurandharabhyam Swantacha Swantaksha Bhavaprada Bhavaprada Pujanabhyam Pujanabhyam Namo Namaha Namo Namaha Shri Guru Padukabhyam Shri Guru Padukabhyam. Line by line. Swarcha Paranam Akhileshtadabhyam Swarcha Paranam Akhileshtadabhyam Swaha Sahayaksha Durandharabhyam Swaha Sahayaksha Durandharabhyam Swantaksha Bhava Pradapujanabhyam Swantaksha Bhava Pradapujanabhyam Namo Namaha Shri Guru Padukabhyam Namo Namaha Shri Guru Padukabhyam. दो दो लाइन एक साथ। स्वार्चा पराणाम अखिलेष्टदाभ्याम स्वाहा सहायाक्ष दुरंधराभ्याम स्वार्चा पराणाम अखिलेष्टदाभ्याम स्वाहा सहायाक्ष दुरंधराभ्याम स्वांताच्च भाव प्रदपूजनाभ्याम नमो नमः श्री गुरुपादुकाभ्याम भावप्रदपूजनाभ्याम नमो नमः श्री गुरुपादुकाभ्याम। पूरा श्लोक। स्वार्चा पराणाम अखिलेष्टदाभ्याम स्वाहा सहायाक्ष धुरंधराभ्याम स्वांताच्छ भाव प्रदपूजनाभ्याम नमो नमः श्री गुरुपादुकाभ्याम। स्वार्चा पराणाम अखिलेशदाभ्याम स्वाहा सहायाक्ष धुरंधराभ्याम स्वांताक्ष भावप्रदपूजनाभ्याम नमो नमः श्री गुरुपादुकाभ्याम। संक्षिप्त meaning. Always engaged in his work, fulfilling the thoughts of devoted disciples, helping the aspirants to realize themselves. Millions and millions of salutation to Guru's Paduka. Line by line, सीखेंगे tune. Swarcha paranam अखिलेष्टदाभ्याम स्वार्चा पराणाम अखिलेष्टदाभ्याम स्वार्चा पराणाम अखिलेष्टदाभ्याम स्वार्चा अखिलेष्टदाभ्याम स्वाहा सहायाक्ष धुरंधराभ्याम स्वाहा धुरंधराभ्याम स्वाहा सहायाक्ष धुरन्धराभ्याम्। स्वाहा सहायाक्ष धुरन्धराभ्याम्। स्वान्ताच्च भाव प्रदपूजनाभ्याम्। पूजनाभ्याम्। स्वान्ताच्च भाव प्रदपूजनाभ्याम्। स्वान्ताच्च भाव प्रदपूजनाभ्याम्। नमो नमः श्री गुरुपादुकाभ्याम्। नमो नमो नमः श्री गुरुपादुकाभ्याम्। नमो नमः श्री गुरुपादुकाभ्याम्। नमो नमः श्री गुरुपादुकाभ्याम्। दो दो लाइन एक साथ। स्वार्चापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्याम्। स्वार्चापराणामखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्याम्। स्वार्चापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्याम्। स्वान्ताच्च भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। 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 पूरा श्लोक। स्वार्चापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्यां स्वान्ताच्च भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। स्वार्चात्पराणामखिलेष्टाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्यां प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। One more time. स्वार्चापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्यां स्वान्ताच्च भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। स्वार्चापराणां क्लेशदराभ्यां महासहायाक्षधुरन्धराभ्यां नमो नमः गुरुपादुकाभ्यां। Verse number 9. Kamadi कामादि Sarpa सर्प Vraja Vraj Garudabhyam गारुडाभ्यां Viveka Vivek Vairagya Vairagya Nidhi Nidhi Pradabhyam प्रदाभ्यां Bodha Bodh Pradabhyam प्रदाभ्यां Dhrita Dhrut Mokshadabhyam मोक्षदाभ्यां मोक्षदा Namo Namah नमो नमः Shri Guru Padukabhyam Shri गुरुपादुकाभ्यां Kamadi Sarpa Vrajagarudabhyam कामादि सर्प गरुडाभ्यां काव्यं Viveka Vairagya Nidhi Pradabhyam Vivek Vairagya प्रदाभ्यां प्रदाभ्यं elongate करना है, आप दोनों जगह में गलत कर रहे हैं। गरुड़ाभ्याम प्रदाभ्याम ऐसा है। बोध प्रदाभ्याम धृत मोक्षदाभ्याम बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम। नमो नमो नमः नमः श्री गुरुपादुकाभ्यां। दो दो लाइन। कामादि सर्प व्रजगारुडाभ्याम विवेक वैराग्य निधि प्रदाभ्याम कामादि सर्प व्रज गरुडाभ्यां विवेक वैराग्य निधि प्रदाभ्यां। प्रदाभ्यं। The last person once again not listening properly and repeating the same mistake. Bodha pradabhyam dhritamokshadabhyam namo namah Shri Guru Padukabhyam. प्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः नमः श्री पादुकाभ्यां। गुरुपादुकाभ्यां। Last letter. पूरा श्लोक। कामादि सर्प व्रजगारुडाभ्याम विवेक वैराग्य निधि प्रदाभ्याम बोध प्रदाभ्याम धृतमोक्षदाभ्याम नमो नमः श्री गुरुपादुकाभ्याम। कामादि सर्प आदि सर्प व्रजगारुडाभ्यां विवेक वैराग्य विवेक वैराग्य निधि प्रदाभ्यां प्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। पादुकाभ्यां। It is like Garuda drying away the snake of passion. It is not to give one wealth like wisdom, detachment, blesses one with wisdom and gives quick salvation to those who seek him. Millions and millions of salutations to my Guru's Paduka. Kamadi Sarpa Vrajagarudabhyam Kamadi Sarpa Vrajagarudabhyam Kamadi Sarpa विवेक वैराग्य निधि प्रदाभ्याम। विवेक वैराग्य निधि प्रदाभ्याम। विवेक वैराग्य प्रदाभ्यां बोध प्रदाभ्याम धृतमोक्षदाभ्याम। बोधप्रदाभ्यां धृतमोक्षदाभ्यां बोध प्रदाभ्याम धृतमोक्षदाभ्याम। बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरु पादुकाभ्याम। नमो नमः श्री गुरु नमो नमः श्री गुरु पादुकाभ्याम। नमो नमः श्री गुरु कामादि सर्प व्रजगारुडाभ्याम विवेक वैराग्य निधि प्रदाभ्याम। कामादि सर्प कामादि सर्प व्रजगारुडाभ्यां एकवैराग्यनिधिप्रदाभ्यां कामादि सर्प व्रजगारुडाभ्याम विवेक वैराग्य निधि प्रदाभ्याम। कामादि सर्प व्रजगारुडाभ्यां विवेक वैराग्य निधि प्रदाभ्यां। बोध प्रदाभ्याम धृतमोक्षदाभ्याम। नमो नमः श्री गुरु पादुकाभ्याम। बोधप्रदाभ्यो मोक्षदाभ्यां नमो नमः श्री गुरु बोध प्रदाभ्याम धृतमोक्षदाभ्याम। नमो नमः श्री गुरु पादुकाभ्याम। धृतमोक्षदाभ्यां नमो नमः श्री गुरु गुरुपादाभ्यां कामादि सर्प व्रजगारुडाभ्याम विवेक वैराग्य निधि प्रदाभ्याम बोध प्रदाभ्याम धृतमोक्षदाभ्याम। नमो नमः श्री गुरु पादुकाभ्याम। कामादि सर्प व्रजगारुडाभ्यां विवेक वैराग्य प्रदाभ्यां धृतमोक्षदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। नमो नमः श्री गुरु पादुकाभ्याम। नमो नमः। श्रीगुरुपादुकाभ्यां विवेकवैराग निधिप्रदाभ्यं बोधाप्रदाभ्यं धृतमोक्षदाभ्यं नमो नमः श्रीगुरुपादुकाभ्यम्। Only one person chanted the entire shloka. Anyway, 8 and 9 आज जो सीखा उसका रिवीजन होगा एक बार। All of you just listen, don't repeat. Verse number 8 and 9. स्वार्चा पराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष दुरन्धराभ्यां स्वान्ताच्छ भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्य निधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां। Now repeat after me. Hare Krishna in the same tone. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna Hare Hare, Hare Rama, Hare Rama, Hare Rama Hare Rama, Rama Rama, Hare Hare, Rama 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 Hare Hare.